प्यारे भक्तों, शनिवार का दिन न्याय के देवता शनि देव को समर्पित है और आज के दिन भगवान शनि देव जिस व्यक्ति पर प्रसन्न हो जाते हैं उसके जीवन से साढ़े साती जैसे परेशानियां सदा के लिए समाप्त हो जाती है और वह व्यक्ति अपने जीवन में फिर कभी किसी प्रकार का दुख नहीं देखता। यदि आप पर शनिदेव की साढ़े साती का असर है, आपके घर में सदा ही दुख बना रहता है, आप जिस कार्य को भी करना चाहते हैं उसमें कोई ना कोई परेशानी आ जाती है, तो आज आपको शनिदेव का यह छोटा मंत्र जाप करना है। जब आप शनिदेव के इस मंत्र का जप करेंगे तो आपको शनिदेव की कृपा के साथ साथ उनके द्वारा दिए गए सभी दुखों से मुक्ति मिल जाएगी। घर में पैसों का भंडार लगने लगेगा, दुख आपके घर से कोसों दूर रहेंगे। आपके जीवन में माता पिता और आपके प्रियजन जिनसे आप प्यार करते हैं सभी के जीवन में खुशियां बनी रहेगी। बस आपको इस मंत्र का जाप आज पूर्ण श्रद्धा के साथ करना है और यदि शनिदेव के इस मंत्र का जाप आप नहीं कर सकते तो आप बस इस मंत्र को अपने मोबाइल पर चलाकर छोड़ दीजिए और इसे केवल 5 मिनट के लिए सुनिए। 5 मिनट बाद आपको स्वयं परिवर्तन नजर आने लगेगा। तो आइए भगवान शनिदेव का यह मंत्र सुनते हैं। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं। रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं। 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 छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।